మునిత్రయ ప్రార్థన. ఏనాక్షరసమామ్నాయమధిగమ్య మహేశ్వరాత్ కృత్స్నం వ్యాకరణం ప్రోక్తం తస్మై పాణినయే నమః. ఏన ధౌతా గిరః పుంసాం విమలైః శబ్దవారిభిః తమశ్చాజ్ఞానజం భిన్నం తస్మై పాణినయే నమః. వాక్యకారం వరరుచిం భాష్యకారం పతంజలిం పాణినిం సూత్రకారంచ ప్రణతోస్మి మునిత్రయం. ఓం నమః పాణిని కాత్యాయన పతంజలిభ్యః శబ్దవిద్యా సంప్రదాయ ప్రవర్తకేభ్యో మునిభ్యో మహద్భ్యో గురుభ్యః. अस्यां कक्षायां गोत्रापत्यय विषय प्रत्ययाः उच्यन्ते. पक् इति तस्य विधान सूत्राणि अनुवर्तन्ते वित् 102 सूत्र. शरद्वच्छुनक दर्भाद् भृगु वत्साग्रयणेषु इति सूत्रम्. अत्र गोत्रापत्ये फक् इति द्वौ अनुवर्तेते. The shabdas are sharadvat, shunaka, darbha. These shabdas, after these shabdas, gotrapatyaya ityarthe फक् इति प्रत्ययः विधीयते. भृगु वत्स आग्रायणेषु इति अनंतर शब्दः. दट इज यथासंख्यं तत्र तेषाम् आदेशः, तेषाम् अर्थस्य विषयः. शरद्वत् शब्दात् फक् प्रत्ययो भवति यदि सः भृगुवंशीयश्चेत्. भृगु अपत्य विशेषे चेत. शुनक शब्दात् फक् प्रत्ययो भवति वत्स गोत्रापत्ये. दर्भ शब्दात् फक् प्रत्ययो भवति गोत्रापत्ये अर्धे यदि आग्रायण वंशीयः आग्रायण गोत्र संबंधी भवति चेत्. सो हियर शरद्वत् शुनक दर्भ इति शब्देभ्यः यथासंख्यं भृगु वत्स आग्रायणेषु इति तेषाम् अनुदेशः. सो we have already explained the वृत्ति. शरद्वत् शुनक दर्भ इत्येतेभ्यः गोत्रापत्ये अर्धे फक् प्रत्ययो भवति यथासंख्यं भृगु वत्स आग्रायण इति एतेषु अपत्य विशेषेषु. सो वी विल गो टू द प्रयोग. शरद्वत् शब्दात् फक् प्रत्ययः. शरद्वत् प्लस फक् फ इत्यस्य आयनादेशः. आयनेयी नीयः फढ खच्छ घादीनां प्रत्ययादीनाम् इति सूत्रेण अत्र तद्धित प्रत्ययेषु फ ढ ख छ घ इति एतेषाम् आदेशाः भवन्ति. फ इत्यस्य आयन आदेशः. सो शरद्वत् प्लस फक् शरद्वत् प्लस आयन. सो शरद्वद शारद्वदायनः इति भवति. वै बिकास् दिस् इस् तद्धित प्रत्यय आदिवृद्धिर्भवति शारद्वदायनः. देन् शुनक शब्दात् फक् क्रियते तर्हि शरद्वत् शब्दात् पक् शरद्वत् शुनक शब्दात् पक् शुनक प्लस आयन
अगेन उकारस्य आदि अचः उकारस्य वृद्धिः शौ भवति शौनकाय शौनकायनः इति रूपं भवति शौनकायः शौनकायनः इति रूपं वात्स्यश्चेत् भवति वत्सवंशीयश्चेदेव भवति दर्भशब्दात् फक् प्रत्यये कृते दार्भायणः इति रूपं भवति दर्भा प्लस् आयन आदिवृद्धि दार्भ भवति दार्भायणः अत्र नकारस्य नकारो भवति रेफादनन्तरं दार्भायणः दार्भायणः इति रूपं भवति यत् आग्रहायणश्चेत् दट् इस् अग्रहायणवंशीयश्चेत् अन्यत्र किं भवति अन्यत्र इत्युक्ते यदि शरद्वत् शब्दः भृगुवंशीयशब्दः न भवति शुनकशब्दः वत्सवंशीयः न भवति एवं दर्भशब्दः आग्रायणवंशीयः न भवति चेत् अत्र शुनक शरद्वत् शब्दात् उत्सर्ग अण् प्रत्ययो भवति शारद्वतः इति रूपं भवति शुनकशब्दादपि उत्सर्गस्य अण् शु प्लस् शु न क शु उकारः उकारस्य वृद्धिः शौनकः इति रूपं भवति दर्भशब्दात् एतद् दर्भशब्दः बाह्वादिगणे वर्तते बाह्वादिगणेभ्यः इय प्रत्ययः विहितः पूर्वसूत्रे सो दर्भशब्दात् गोत्रापत्य इत्यर्थे इय भवति सो दार्भिः इति रूपं भवति दार्भिः इति रूपम् आग्रायणश्चेतेव भवति आग्रायणः इति अर्थः न भवति चेत् दार्भिः इति रूपं भवति सो दिस् सूत्र इस् आफ्टर् आल् शरद्वत शुनक शब्दौ एतौ द्वौ शब्दौ बिदादिगणे वर्तेते ताभ्यां पूर्वसूत्रेण अथवा वक्ष्यमाणसूत्रेण 104 सूत्रेण अयि प्राप्तं तस्य अपवादः पुरस्ताद् अपवादः अत्र फक् विधीयते अनन्तरं नेक्स्ट् सूत्र 4.103 द्रोण पर्वत जीवन्ताद् अन्यतरस्यां गोत्रापत्ये इति अनुवर्तते and then phak also the shabdas are here drona parvata जीवन्त इति एतेभ्यः शब्देभ्यः गोत्रापत्ये इत्यर्थे अन्यतरस्यां फक् प्रत्ययो भवति इतः पूर्वम् उक्त अत इय इति इयः बिकास् दीस् आर् आल् अकारान्ताः द्रोणः द्रोण पर्वत जीवन्त अत इ इति इ प्राप्ते पूर्वसूत्रेण तस्य अपवादत्वेन फक् प्रत्ययो भवति Now let us take the examples, the prayogas. Drona plus phak. Pakarasya ayanadeshah. Drona plus ayana. Adi vruddhihi drauna bhavati. Draunayanaha. Anyatarasyaam ityuktam vikalpatvena I api bhavati. I krute drona plus I draunihi iti rupam bhavati. पर्वत शब्दात् फकि कृते पर्वत प्लस आयन आदि वृद्धिः पार्वतायनः विकल्पेन इय कृते पर्वत प्लस इय पार्वतीः इति रूपं भवति जीवन्त शब्दात् जीवन्त प्लस फक् जीवन्त प्लस आयन आदि वृद्धिः जैवन्तायनः विकल्पात् इय कृते जीवन्त प्लस इय जैवन्तिः इति रूपं भवति
Then about Drona Shabda Vishayaha, we have to mention a special thing here. Now Drona Shabdat Gotrapachyardhe Draunayanaha Ichuktam. Then in Mahabharata, one particular Drona is there. The guru of Pandavas and Kauravas, appointed by Dhritarashtra for teaching them martial arts. So, Tasya Anantaraputraha, Anantaraputraha ichukte immediate son. Tasya Anantaraputraha ityarthe tatra Mahabharate Draunayanaha iti Gotrapachyardhasya प्रयोगः कृतः तत्र कथं भवति एतद् तत्र अनन्तरापच्ये इय एव भवति किल द्रोणशब्दात् इये भवति द्रौणिः भवति कथं द्रौणायनः इति महाभारते वर्तते that means द्रौणायनः इति by this sutra it has been this ayana pak pratyaya has been imposed here for Gotrapachyardha, natu Anantara Apachyardha. So how do you explain this? It is told this Drona Shabda, this is Mahabharata Dronaha Nasti, Anadihi Dronaha. That is, before the Drona of Mahabharata, there were several great persons with the same name. So those names are to be taken. So if those names are taken, Draunayanaha iti tesham gotrapacye bhavati eva. Bharatakalinaha Dronasya vishaye anantara apacye ardhe Draunihi eva bhavayet. Kintu Draunayanaha iti atra शब्दस्य उत्पत्तिः महाभारते कथम अभूत् इत्युक्ते उच्यते अनंतर अपच्य विषये गोत्रापच्य विषयस्य अध्यारोपणेन अध्यारोपणं मीन्स erroneously attributing the property of gotrapacya on anantara apacya. Erroneously means by mistake attributing, because this Drona Shabda, Anadi Drona Shabda, Mahabharata Drona Shabdopi, they are heard in the same way because they have got same sound. So Shruti Samanyat atra Gotrapacya ardhe adhyaropanam kritam. Kintu साक्षात् अनंतरापच्ये केवलं द्रौणिः एव उच्येत. Now let us go to the next sutra 104. Anrushyanantarye bidadibhyo ai gotrapacye iti anvartate, because the pratyaya has been mentioned in the sutra itself, ai iti. Anrushyanantarye bidadibhyo ai. Bidadi ganaha. Bidadi gane ye vartante shabdaha tebhyaha etat karyam. Ai pratyayah. Gotrapacye bhavati. We can take this in two sentences. That is, one sentence reads Bidadibhyaha Bidadi ganastha shabdebhyaha gotrapacye icharthe ai pracyayo bhavati. That is one sentence. The second sentence we can divide like this. Atra bidadi gane ye anrishi shabdaha vartante. Anrishi means na rishihi. Rushivachaka bhinna shabdaha yadi bhavanti. In fact, we are going to read the bidadi gana. There some words like putra, dauhitra, etc. are there. So they are not rishivachaka shabdaha. So anrishi shabdaha ye vartante tasmin gane tebhyaha
एतद् ऐ प्रत्ययः अनन्तरापत्यार्धे भवति. सो डायरेक्ट सन्स् इत्यर्थे, नाट् दि sons of sons, grandsons of sons, etc., etc. Already we have discussed this gotra apatya and apatya separately. Apachyam generally means the next one's direct son. Gotra apachyam means apachyam pautra prabhuti, down from the grandsons. They are called apatya, gotra apatya. Gotra apatya pratyayas are to be enjoined to grandsons and downwards, and for direct apatya we have defined other pratyayas. So here let us take the first sentence. Bida shabdat gotra apatye ai. Bida plus ai. Baidaha. You will find that an and ai, the swarupa is same thing. Because of the irth, they get different swaras. So bida shabdat ai. Baidaha. Gotrapachyarthe. Urva is the next word in the Gana. Urva shabdat gotrapacye ai. Urva plus ai. It creates adi vruddhi. Aurvaha. Then whatever the Rushivachaka Bhinna Shabdas are contained in this Gana, Tebhyaha Apachyarthe, Samanya Apachyarthe ai bhavati. So, Putra Shabdaha Tatra Pathyate Gane. We are going to read all the words in the Gana. Putra Shabdaha Vartate Atra. Putrasya Putraha. That means apachyarthe, direct son. Putrasya putraha ityarthe putra shabdat ai. Putra plus ai iti sthite adi vruddhi pautraha bhavati. Duhitru shabdaha pathyate. Duhitru plus ai. Adi vruddhi. Dauhitru plus a. Dauhitraha. Dauhitraha means the grandson by daughter. Pautra means the grandson by son. Nanandru shabdaha pachyate atra. Nanandru shabdat nananduhu putraha ityarthe ai prachayo bhavati. Nanandru plus ai. Adi vruddhi. Nanandru plus a. Nanandraha iti rupam bhavati. So, in gotrarthe eva, gotrapachyarthe eva bhavati etat karyam bidadibhyaha. Yadi gotrapachyartha nasti chet, tatra bidadibhyaha, by the erstwhile sutra, bidadibhyascha iti sutrena, tatra iya bhavati. In different meanings than gotrapachya. So, bida plus e iti sthite baidihi iti rupam bhavati. Now, bidadi gana, it will be read just for knowing the ending letters of the words. There are so many names. The names of those persons are not very much heard in kavyas or in sahitya also. They are all, some people are rishis, some people are rajarshis. Evam. So, Bida, Urva, Kashyapa, Kushika, Bharadwaja, Upamanyu, Kilalapa, Kidarbha, Vishwanara, Rushishena, Rutabhaga, Haryashva, Priyaka, Apastambha, Kuchavara, Sharadvat, Shunaka, Dhenu, Gopavana, Shigru, Bindu, Bhajana, Ashwavatana, Shamaka, Shaparna, Harita, Kindasa, Vahyaska, Arkalusha, Vadshosha, Vishnuvruddha,
प्रतिबोध रथंतर रथीतर गविष्ठिर निषाद मठर मृद पुनर्भू पुत्र दुहितृ ननांद्रु one ganasutram vartate at the end parastri parasamcha. So parastri iti shabdat gotrapachyarthe ai prachayo bhavati parastri shabdasya adeshah parasha shabdah adeshah bhavati. So we have to replace parastri with parasha. परस्त्री प्लस ऐ इति स्थिते अपच्यार्धे परस्त्री शब्दस्य परशु आदेशः. सो परस्त्रियाः अपत्यम् इत्यर्थे परशु प्लस ऐ उकारत्वात् ओर् गुणः आदिवृद्धि पारशव इति रूपं भवति. पारशवः परस्त्रियाः अपत्यं पारशवः इति. देन् we will go to the next sutra. Gargadibhyo yain gotre apatye gotrapachyarthe ichartha. Gargadibhyah gotrapachyarthe yai prachayo bhavati. Yai ichatra yakarah itu bhavati. नित्वात् आदिवृद्धि इत्यादि कार्याणि भवन्ति बिकॉज दिस इज तद्धित प्रत्यय. सो इन यै या विल रिमेन. सो गर्ग शब्दात् यै कृते गर्ग प्लस या आदिवृद्धि गार्ग्यः गर्ग तत्र अंतिम अकारस्य लोपः यस्येति च इति गार्ग्यः. देन you read vatsa shabdah in the gana next to garga. Vatsasya vatsa shabdat gotrapachyarthe yai vatsyah iti rupam bhavati. So gargadi gana we will just read a few words. Garga vatsa samskriti aja vyaghrapat ityadayah. I have not read here all the words. In certain words, there are some visheshas. There are some unique characteristics. So, where unique characteristics are remaining, those words will be taken for detailed explanation. Manu shabdaha atra gane pathyate. Manu shabdaha. Manu plus gotrapachyarthe yahi prachayah. So manu plus ya iti sthite आदिवृद्धि उकारत्वात् ओर गुणः मानो प्लस या भवति अवादेशः मानव्यः इति भवति. Then we find one prayoga often in literature मानवी इति. मानवी प्रजाः इति उच्यते. How this मानवी शब्दः has been produced here? गोत्रापच्ये यही भवति. साधारण सामान्य अपच्यार्थे प्रथम प्रत्ययः प्राग्दीव्यतो अण् इति यदुक्तम् अस्ति उत्सर्ग प्रत्ययः तदेव भवति अण् भवति. सो सामान्य अपच्यार्थे मनु शब्दात् अण्. सो मनु प्लस आ इति स्थिते आदिवृद्धि उकारस्य ओकारः अवादेशः. सो मानव इति शब्दः भवति. मानव शब्दात् स्त्रियां मानवी भवति. अत्र मानवी प्रजाः इति अत्र प्रजाः इति स्त्रीलिङ्गे वर्तते इति कृत्वा मानव शब्दादपि स्त्री प्रत्यये कृते मानवी इति भवति. आल्सो in this gana we find jamadagni शब्दः and parashara शब्दः. Here gotrapachyarthe yai pratyayah vihitah. So but sometimes in the literature
and other Puranas, we find Jamadagniyaha iti Jamadagni Shabdat Yai Prachayah. Jamadagniyaha Kevala Anantara Apachyarthe. Anantara Apachyarthe Jamadagniyaha iti Shabdasya Utpadanam Drusyate Bahutra. Katham etad ichukte etadapi yatha purvam गोत्रापच्ये एव यई प्रत्ययो भवति अत्र यई प्रत्ययः उक्तः केवल अनंतर अपच्यार्थे अपि that is for anantara apachyartha the property of gotrapachya has been attributed here erroneously adhyaropanam kritam so gotra rupasya adhyaropena etad karyam bhavishyati. So, Jamadagniyaha means Jamadagnehe son named Rama. Otherwise, he is called Parashurama. He is called Jamadagniyaha. Actually, Yai Prachaya is to be imposed only in Gotrapachya, but here in Anantara Apachyarthe api that Prachaya used here. Suppose if you want to use the correct Prachaya, Jamadagni Shabdat, अत्र जामदग्नः इति भवति. जमदग्नि प्लस ययि न भवति. अनंतरापच्य विवक्षाया ऋषि बिकॉज जमदग्नि इज ऋषि तत्र अण् भवति. जमदग्नि प्लस अण् इति स्थिते आदिवृद्धिः इकारस्य लोपः अंच इकारस्य यस्य इति च इति जामदग्नः इति रूपं भवति. सो आल्सो व्यासः महाभारतादि काव्येषु पुराणेषु च व्यासः पाराशर्यः इत्युक्तम्. Actually on Parashara Shabda is contained in this Gargadigana. Parashara Shabdat Gotrapachye eva Yai Prachyo bhavati. So Parasharya iti rupam Gotrapachyarthe eva bhavet. Kintu atra Anantara Apachyarthe, direct son of Parashara, also is called Parasharyaha, Vyasaha. So how is it? This is only attribution, adhyaropanam. That means erroneous attribution of Gotrapachya Prachayaha on Anantarapachya Prachayaha. So if you actually Anantarapachya Prachayaha upayuktaschet kim bhavati Parashara, because Parashara is also Rushi, tasmad an bhavati, Parashara plus an Parasharaha iti bhavati. Now let us go to the next sutra. 106. Madhubabroho Brahmana Kaushikayoho Gotrapachye Yai iti anuvartate. Madhubabroho Madhu shabdaha Babhru shabdaha Etayoho ityarthaha. Brahmana Kaushikayoho Madhu shabdacha Babhru shabdacha Gotrapachye Yai Prachayo bhavati Yadha Sankhyam Brahmana Kaushikayoho. That means Madhu Shabdat Gotrapachye Yai bhavati Yadi the Utpanna Shabdaha Brahmana Vamsiyah Chet. Evam Babhru Shabdadapi Gotrapachyarthe Yai Prachayo bhavati Yadi Utpanna Shabdaha Kaushika Vamshiyaha iti yadhe bhavati chet. So this is the meaning of the sutra. Madhu shabdat babhru shabdat cha gotrapachye yai prachayo bhavati yadha sankhyam brahmane kaushike cha vachye. So let us take the prayogas. Madhu shabdat yai madhoho gotrapachya mityarthe. Ma madhu plus yai या आदिवृद्धि उकारत्वात् और गुणः माधव्यः मधो प्लस आ इति स्थिते माधो प्लस आ इति स्थिते ओकारस्य अवादेशः माधव्यः. एतद् ब्राह्मणवंशीयश्चेत् एवं रूपं भवति.
यदि अब्राह्मणवंशः माधवशब्दात् मधुशब्दात् अण्णेव भवति, मधु प्लस अण् माधो प्लस आ माधवः। सो माधव्यः इति एकं रूपं यदि सः कौशिकवंशीयः भवति, यदि ब्राह्मणवंशीयः भवति, यदि ब्राह्मणवंशीयः नास्ति माधवः इति भवति। बभ्रुशब्दात् ययि भवति कौशिकः इत्यर्थे, दट् मीन्स् कौशिकवंशीयः इत्यर्थे। बभ्रुशब्दात् ययि, बभ्रू प्लस् ययि, अत्रापि आदिवृद्धि उकारस्य ओकारः, बाभ्रो य अवादेशः, बाभ्रव्यः। कौशिकः इति अर्थः नास्ति चेत् तत्र बभ्रुशब्दात् अण् भवति बाभ्रवः। अत्र एकः विशेषः वर्तते, एतद् बभ्रुशब्दः गर्गादिगणे पठितं। गर्गादिभ्यो ययि इति उक्तसूत्रेण, इतः पूर्व उक्तसूत्रेण। सो गर्गादिभ्यो ययि इति, बिकास् दट् बभ्रू इस् इन्क्लूडेड् इन् दि गर्गादिगण, एनीहौ ययि भवत्येव। देन् वै दिस् पुनरुक्ति हियर्? पुनः अस्मिन् सूत्रे तद् विहितम् इति कृत्वा देर् इस् ए न्याय in grammar, that is, when a particular thing has been already imposed, when it is again told, niyama, for the sake of restricting only, that has been told. That is, here the punarukti grahanam kimartham krutam, why that is has been taken again here? The reason is niyamartham, that is, only when babhru shabdaha, babhru shabdat yai prachayo bhavati, only when it means kaushika vamshiyaha. Anyatra na bhavati iti niyamardham etat punaruktihi uktaha. Anantaram, another point is Gargadi Gana Tatra. I think we have not fully read the Gargadi Gana. We have taken only a few words. That Gargadi Gane ekam antargata ganaha bhavati. Sarvatra lohitadi katantebhyaha iti sutrena purvakta sutrameva atra antargata karyam swa iti bhavati striyam. So babhru shabdat tasya gotrapachyam ityarthena striyam बाभ्रवायणी इति रूपं भवति. कस्मात् बभ्रु शब्दात् आयन प्रत्ययः बाभ्रवायन. दिस आयन प्रत्यय इज बिकॉज ऑफ स्फा, स्त्रियां स्फा भवति इत्युक्तं. सो फा इत्यस्य आयनादेशः. सो बभ्रू प्लस आयन बाभ्रवायणः भवति. स्त्रियां ग्नीप् भवति, बाभ्रवायणी इति भवति. Now let us go to the next sutra. Kapi bodhad angirase gotrapachye and yai iti anuvartete. The words here are kapi and bodha. Kapi bodha, they are combined in a dvandva samasa, samahara dvandva. Tasmat panchami kapi bodhat iti. Kapi bodhat, that means kapi bodha shabdabhyam ityartha. Angirase, yadi angirasa vamshe yadi bhavati, angirasa gotre bhavati chet, angirasa gotriyaha bhavati, तत्र गोत्रापच्यार्धे ययि प्रत्ययो भवति कपि शब्दाच्च बोध शब्दाच्च. Let us take the prayogas here on kapi and bodha. Kapehe gotrapachyam ityarthe kapi plus yai.
कपि प्लस या आदिवृद्धि इकारस्य यस्येति च इति लोपः सो काप् भवति काप् प्लस या काप्यः व्हाट डज इट मीन कपिवंशे जातः किंतु आंगिरस गोत्रीयः इत्यर्थः बोध शब्दात् बोधस्य गोत्रापत्यम् इत्यर्थे बोध प्लस यै आदिवृद्धि बो बिकम्स बौ धकारादनन्तरम् अकारस्य लोपः यस्येति च इति सो बौद्ध भवति तस्मात् या बौद्ध्यः इट मीन्स बोधस्य वंशे जातः आंगिरस गोत्रीयः इत्यर्थः बिकॉज दिस आंगिरसे इत्युक्तम् अत्र यत्र आंगिरसः इति गोत्रापत्यार्थः न भवति तत्र यै प्रत्ययो न भवति सो कपि शब्दात् किं भवति वक्ष्यमाण सूत्रेण वी आर गोइंग टू कम अक्रॉस दिस सूत्र आफ्टरवर्ड्स 4.1.122 इतश्च अनीयः इति सूत्रेण ढक् विहितम् इकारान्तेभ्यः धातु शब्देभ्यः इयन् इय इति भिन्न प्रत्ययान्तेभ्यः ढक् प्रत्ययो भवति तद्धितः इति सो कपि शब्दः इकारान्तः ढक् प्रत्यये कृते कपि प्लस ढक् ढकारस्य ढा इत्यस्य एयादेशः आयनेयी नीयः इति सूत्रेण ढकारस्य एयादेशः सो कपि प्लस एय आदिवृद्धि इकारस्य लोपः कापेयः इति रूपं भवति इति तत्र अर्थः कः कपिवंशजातः किन्तु कापेयः इति आंगिरसगोत्रस्य नास्ति चेत् कापेयः भवति अथवा आंगिरसगोत्रस्य पुरुषः चेत् काप्यः इति इतः पूर्वम् उक्तम् सो हियर आल्सो बोधशब्दात् आंगिरसगोत्रोद्भवः नास्ति इति अर्थे बोधशब्दात् इय प्रत्ययो भवति बोध प्लस इय बौधिः इति रूपं भवति अत्रापि एक कश्चन विशेषः वर्तते कपि शब्दः एतदपि गर्गादिगणे पठितः तेनैव गर्गादिभ्यो यै इति सूत्रेणैव यै भवति पुनः अत्र अस्मिन् सूत्रे तद् स्वीकरणं किमर्थं कृतं नियमार्थं कृतम् आंगिरसगोत्रापत्यम् इत्यर्थे एव यै भवति इति नियमार्थम् एवं गर्गादिगणे अंतर्गणे पठितः सर्वत्र लोहितादि कथन्तेभ्यः इति सूत्रात् अंतर्गत कार्यं स्त्रियां स्फ इत्युक्तं पूर्वसूत्रेण 4.1.18 सो इफ दैट इज टेकन इन स्त्री प्रत्यय कपि शब्दात् स्फ फ इत्यस्य आयनादेशः काप्यायनः इति भवति कपि प्लस आयन आदिवृद्धि इकारस्य लोपः काप्यायनः स्त्रियां काप्यायनी इति रूपं भवति नौ नेक्स्ट सूत्र वतण्डाच्च आंगिरसे इति अनुवर्तते वतण्ड शब्दादपि आंगिरसे गोत्रापत्ये यै प्रत्ययो भवति इति तस्य अर्थः वतण्ड शब्दात् यै प्रत्ययः वतण्ड प्लस या आदिवृद्धि वतण्ड शब्दात् अन्तिम अकारस्य लोपः वातण्ड्यः इति भवति नो वतण्ड शब्दात् यै प्रत्यये कृते वातण्डयः इति भवति अदरवाइज
आंगिरस गोत्रीयः नास्ति चेत् वतंड शब्दात् उत्सर्गः प्राग्दीव्यतो अण् इति अण् विहितं भवति. सो वतंड प्लस अण् वातंडः. देन् नेक्स्ट सूत्र 41109 लुक् स्त्रियाम्. अत्र वतंडात् इति अनुवर्तते, आंगिरसे इति अनुवर्तते, यै इति अनुवर्तते. सो स्त्रियां नाम आंगिरसे गोत्रापच्ये वतंड शब्दात् यद् उत्पद्यते शब्दः तत्र स्त्रियां लुक् भवति. कस्य लुक् भवति? यै प्रत्ययस्य लुक् भवति वतंड शब्दात्. वतंड शब्दात् आंगिरसी इति स्त्रियां यै प्रत्ययस्य लुक् भवति. सो व्हेन दैट लुक् इज मेड, what will happen? वतंड शब्दात् गोत्रापत्यार्थे वतंडाच्च इति सूत्रेण वातंड्यः इति रूपम् उत्पन्नम्. सो तस्मात् किं भवति? यै स्त्रियां यै लुक् भवति चेत् वतंड, when यै is dropped, the karyani, because of the nimitta of यै, whatever karyani have been imposed, they are also dropped. So vatanda plus striyam e vatandi iti rupam bhavati. आंगिरस वंशे वतंड वंशे जाता स्त्री इत्यर्थे. आंगिरस गोत्रे वतंड वंशे जाता स्त्री इत्यर्थे वतंडी भवति. देन व्हाई दिस आंगिरसे इत्युक्तम? आंगिरस गोत्र विषये एव एतत् कार्यं भवति. व्हाट इज द कार्यं हियर? ययः लुक्, स्त्रियां ययः लुक् आंगिरस गोत्र विषये एव भवति. यद् भिन्नार्धे भवति तत्र श्वः भवति. सो वातंडायनी इति भवति. वतंडा प्लस आयन वातंडायनी. वतंड, दिस बिकम्स यै कृते वातंड्य, वातंड्यायन स्त्रियां वातंड्यायनी. अत्र बिकॉज इफ द वतंड शब्द इज टेकन एज ए ऋषि शब्द, शिवादिभ्यो अण् इति वक्ष्यमाण सूत्रेण अण् भवति. अण् भवति चेत् वतंड शब्दात् वातंडः इति रूपं भवति. स्त्रियां वातंडी इति रूपं भवति ग्नीप् कारणेन. देन लेट अस गो टू द नेक्स्ट सूत्र. अश्वादिभ्यः फै गोत्रापच्ये इति अनुवर्तते. अश्वादिगणः, अश्वादिभ्यः गोत्रापच्यार्धे फै प्रत्ययो भवति. अश्वादिगण we will be reading now. There अश्व शब्दः, अश्मन् शब्दः, प्रथम शब्दः अश्व शब्दः. अश्वस्य गोत्रापच्ये इत्यर्थे फै प्रत्ययः. सो अश्व प्लस फै, फकारस्य आयनादेशः. अश्व प्लस आयन, आदिवृद्धि, आश्वायनः. अश्मन् शब्दात्, अश्मन् शब्दात् फै आयन आदेशः. दिस इज नकारांत शब्दः. नस्तद्धिते इति तद्धितेषु प्रत्ययेषु परेषु तत्र नकारान्तस्य शब्दस्य टेर् लोपो भवति. सो अश्मन् शब्दे अन् इत्यस्य लोपः भवति. इट विल बी ड्रॉप्ड. सो इट विल बिकम अश्मन् प्लस आयन आश्मायनः इति भवति. देन वी विल रीड द अश्व गण. अश्व, अश्मन्, शंक, बिद, पुटा, रोहिण, पुट, रोहिण, खर्जूर, खर्जूल, पिंजुर, भडिल, भंडिल, भटित, भंडित, भंडिक, प्रहृत, रामोद, क्षत्र, ग्रीवा, काश,
गोलङ्क्यः अर्कः स्वप्न ध्वन पाद चक्र कुल पवित्र गोमिन् श्याम धूम धूम्र वाङ्मिन् विश्वानर कुट वेश शप आत्रेये. We will take up this, the Vivaranam of this Shapa Atreya afterwards. Natta tada nada grishma arha vishamya vishala giri chapala chunam dasaka vailya dharma anuduhya anaduhya pumsijataha अर्जुन शूद्रक सुमनस दुर्मनस शांत प्राच्य कित काण चुंप सविष्ठा वीक्ष्य पविंदा. देन ए गणसूत्रम इज देयर. आत्रेय भारद्वाजे कुत्स आतव कितव शिव खदिर. अनदर गणसूत्र भारद्वाजे भारद्वाज आत्रेये. अत्र दिस हैज बीन रेड बाय मी because certain words at least they need some explanation. Asmin Gane there are some words prachayantaha, tadhita prachayantaha. They have been read here. Then when prachayantas are read here, what does it mean? Yuni tat prachayah bhavati. Yuvapachyardhe tat prachayah bhavati. Because Gotrapachyardha prachaya has been already added in the words. So when they are used here, because they are used here, we have to conclude that those shabdas, they will get this karya in Yuvapachyardhe. Yuvapachya already we have explained. That is, Jivati Vamsye Yuva Prachayaha. When the Adi Purusha of the Vamsha is still living, the person's grandsons and downwards, they are given Yuva Prachya, Yuvapachya Prachayaha. So here, why this Yuni Prachaya is to be taken here in the case of Prachayanta Shabdas? Earlier we have read a sutra, Eko Gotre. Gotra Prachayaha Uktaha Yuktaha Shet Punaha Aparo Gotra Prachayaha Na Upapadyate Chuktam. Because they are mentioned here, Gotradhikare api ye Gotra Prachayantaha Pathyante Tebhyaha Gotrad Yuni Astriyam iti Yuni Prachayaha Vijnayate. So we have to take them for the sake of Yuvapachya. For example, Vailya Shabdaha Patitaha Atra. Vailya Shabdaha is already having Yai Prachayaha. So this is Yai Prachayantaha, Gotrapachya Prachayantaha. So this, when you add Pai by the sutra, Vailya plus Ayana. Vailyayanaha. Vailyayanaha yuva ichyarthe bhavati. Vali gotrapachye vailyaha. Tasya apachyam vailyayanaha yuva. Another word anaduhya iti svikrutaha tatra gane. Gotra prachayantaha eshaha. Gargadishu pachyate. तस्माद् यूनि प्रत्यये पै भवति. आनडुह्य प्लस पै. पा इत्यस्य आयनादेशः. आनडुह्यायनः युवा. मध्ये पुंसि जात इत्युक्तम्. जात शब्दात् पुंसि पुंलिङ्गे वर्तमानात् पै प्रत्ययो भवति इत्यर्थः. जातस्य अपच्यं जाता प्लस पै. Jatayanaha. Why Pumsi is added here? Striyam dak prachayo bhavati. So Jatayaha apachyam ichyarthe Jata plus eya Jateyaha iti bhavati. Dak
पडगजघाम् इति ढकारस्य एयादेशः. Another word in the middle, शप आत्रेये इति गणसूत्रम् उक्तं. शपशब्दात् पै भवति, शापायनः इति रूपं भवति, आत्रेयवंशीयश्चेदेव भवति. अन्यत्र किं भवति? यदि आत्रेयवंशीयः नास्ति चेत् शपशब्दात् ई कृते अत ई इति ई कृते शापिः इति रूपं भवति. अनदर सूत्र गणसूत्रम इज टोल्ड देयर आत्रेय भारद्वाजे. आत्रेय शब्दात् पै प्रत्ययो भवति, आत्रेयायणः इति रूपं भवति, भारद्वाजवंशीयश्चेत्. यदि भारद्वाजवंशीयः नास्ति तत्र आत्रेय शब्दात् आत्रेयः इति रूपं भवति. अनदर गणसूत्रम भारद्वाज आत्रेये. सो भारद्वाज शब्दात् भारद्वाज आल्सो इज ए प्रत्ययान्त शब्दः. भारद्वाज शब्दात् फै प्रत्ययो भवति, भारद्वाजायनः इति रूपं भवति. भारद्वाजायनः इत्युक्ते आत्रेयवंशीयः इति अर्थः. अन्यत्र आत्रेयवंशीयः इति अर्थः नास्ति चेत् ऋष्यादि अण् प्रत्ययो भवति, भारद्वाजः इति. अनन्तरं सूत्रम् उच्यते भर्गात् त्रैगर्ते. भर्गशब्दात् गोत्रापत्ये पै इति अनुवृत्तं. त्रैगर्ते इत्युक्ते त्रैगर्ते गोत्रे इत्यर्थः. सो भर्गशब्दात् त्रैगर्ते गोत्रे गोत्रापत्ये फै प्रत्ययो भवति. सो भर्गशब्दः भर्ग तस्मात् फै त्रैगर्ते चेत् नाम त्रैगर्तगोत्रीयः चेतेव. सो भर्ग प्लस फै, भर्ग प्लस आयन, आदिवृद्धिः अकारस्य लोपः यस्येति च इति भार्गायणः इति रूपं भवति. अत्र नकारस्य नकारत्वं भवति. भार्गायणः इत्युक्ते त्रैगर्तः, त्रैगर्तगोत्रीयः इत्यर्थः. अन्यत्र त्रैगर्तगोत्रीयः इति अर्थः नास्ति चेत् भर्गशब्दात् अत ई इति ईय प्रत्ययो भवति, भार्गिः इति रूपं भवति. सो नेक्स्ट सूत्र विल टेक अप 4.1.12. शिवादिभ्यो अण्. From this sutra onwards, this gotrapatya iti na anuvartate. So they are all in samanya apatya vishaye prachayaha. Shivadibhyo anna tasya apachyam. Atra gotrapatyah iti ardha nasti, samanya samanyena prachayaha. शिवादिभ्यः अपच्ये इत्यर्थे अण् प्रत्ययो भवति. अत्र इतः पूर्व उक्तस्य इय इत्यादीनाम् अपवादः. अत इय इति सूत्रेण इय उक्तः, तस्य अपवादत्वं. शिवस्य अपच्यं, शिव प्लस अण्, शिव प्लस आ आदिवृद्धि शैवः. प्रौष्ठस्य अपच्यं, प्रौष्ठ प्लस ऐ प्रौष्ठः, प्रौष्ठ प्लस अण् प्रौष्ठः. शिवादिगणः पठ्यते. तेषु अपि केचन विशेषांशाः वर्तन्ते. तेषां विवरणार्थम् एतत् सम्पूर्णं पठ्यते. अनन्तरं विशेषविषयाः यत्र यत्र वर्तन्ते तान् स्वीकुर्मः. शिव, प्रौष्ठ, प्रौष्ठिक, चण्ड, भूरि, सन्धि, मुनि, कुठार, अनभिम्लान, ककुत्स्थ, कहोड, लेख, रोध, खञ्जन, कोहड, पिष्ठ, हेहय, खञ्जार, खञ्जाल, सुरोहिका, पर्ण, कहुष, परिल, वतण्ड, तृण, कर्ष, क्षीरह्रद, जलह्रद, परिशिक, जटिलिक, गोफिलिक,
बधिरिका मंजीरक वृष्णिक रेख आलेखन विश्रवण रवण वर्तनाक्ष पिटक पिटाक तृक्षाक नभाक ऊर्णनाभ जरत्कारु उत्क्षिपा रोहितिक आर्यश्वेत सुपिष्ट खर्जूरकर्ण मसूरकर्ण तृणकर्ण मयूरकर्ण खंडरक तक्षन् ऋषिषेण गंगा विपाश यस्क लक्ष्य द्रुघ अयस्थूण भलंदन विरूपाक्ष भूमि इला सपत्नी गणसूत्रम द्वेषो नद्याः अनदर गणसूत्रम त्रिवेणी त्रिवणम च. In this gana there are so many akaranta shabdaः. akaranta shabdanam अत ई इति ई प्राप्तः. सो तस्य अपवादत्वेन अत्र अण् उक्तः. And then the second point is मुनि संधि भूमि भूरि इति शब्देषु इतश्च अनियः इति सूत्रेण प्राप्तस्य ढक् प्रत्ययस्य कमिंग सूत्र 41122 इतश्च अनियः इति इकारान्तेभ्यः ढक् प्रत्ययो भवति इत्युक्तं तस्य अपवादत्वेन अत्र अण्कृतम्. सुरोहिका बधिरिका इला सपत्नी इति स्त्री प्रत्ययान्ताः. सो स्त्रीभ्यो ढक् इति प्राप्तस्य दिस इज आल्सो कमिंग सूत्र 41120 द्वचः 41121 तेभ्य ताभ्यां प्राप्तस्य ढक् प्रत्ययस्य अपवादः. सो some more special points are there in this Shivadi Gana. We will take them up later in the next class. Om Sahana Bhavatu Sahanau Bhunaktu Saha Viryam Karavavahai Tejasvinavadhitamastu Ma Vidvishavahai. Om Shanti Shanti Shanti.